ॐ विश्वं विष्णुर्वस्सत्कारो भूतभव्या भवप्रभुः भूतकृद्भुतभृभावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परमा गतिः अव्याहि पुरुषसाक्षी क्षेत्रज्ञोऽक्षर एव च बुधिः योगो योगविदां नेता प्रधानपुरुषेश्वरः नारसिंहवपुः श्रीमान् केशवपुरुषोत्तमः सर्वशर्वशिवः स्थाणुर्भूतादिर्निधिरव्याय सम्भवभावनुभर्ता प्रभवः प्रभुरीश्वरः स्वयंभूः शम्भुरादित्यः पुष्कराक्षो महास्वनः अनादिनिधनो धाता विधाता धातुरुत्मः अप्रमेयो हृषिकेश पद्मनाभोऽमरप्रभुः विश्वकर्मा मनुस्त्वष्टास्तविष्ठस्थविरो ध्रुवः सग्राहः शाश्वतकृष्णलोहिताक्षप्रकर्दनः प्रभूतस्त्रिककुब्धामपवित्रं मङ्गलं परं सपः ईशानप्राणदः प्राणो ज्येष्ठः श्रेष्ठः प्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमी धन्वी मेधावी विक्रमः क्रमः अनुट्मो दुराधर्षकृतज्ञः कृदिरात्मवाणः सुरेशः शरणं शर्म विश्वरेता प्रजाभवः अहः संवत्सरो व्यालप्रत्ययः सर्वदर्शनः अजः सर्वेश्वरः सिद्धा सिद्धि सर्वादिरच्युतः वृषाकपिरमेयात्मा सर्वयोगविनिष्टः यदिनः वसुर्वसुमनाः सत्यः समात्मा संमितः समः अमोह पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः पुरः रुद्रो बहुशिरा बभ्रुर्विश्वयोनिः शुचिश्रवः अमृतः शाश्वतस्थाणुर्वरारोहो महातपः सर्वगः सर्वविद्भानुर्विश्वक्सेनो जनार्दनः वेदो वेदविदव्यङ्गो वेदाङ्गो वेदवितकविः लोकाध्यक्षसुराध्यक्षो धर्माध्यक्षः कृताकृतः चतुरात्मा चतुर्व्यूहश्चतुर्दष्टश्चतुर्भुजः भ्राजिष्णुर्भोजनं भोक्ता सहिष्णुर्जगादिजः अनघो विजयो जेता विश्वयोनिः पुनर्वसुः शिष्टं सुरेशः शरणं शर्म विश्वरेता प्रजाभवः अमयं मासनुभाद्युवृषातीनद्रिमस्त्रश उपेन्द्रो वामनः प्रांशुरमोघः शुचिरूर्जितः पतीन्द्रः सङ्ग्रहः सर्गो धृतात्मा नियमो यमः वेद्यो वैद्यः सदा योगी विरहा माधवो मधुः अतीन्द्रियो महामायो महोत्साहो महाबलः शिष्टम् महाबुद्धिर्महावीर्यो महाशक्तिर्महाद्युतिः अनिर्देशवपुः श्रीमन्मेयात्मा महाधृतृकनतः महेश्वासो महीभरिता श्रीनिवासः सतां गतिः अनिरुद्धः सुरानन्दो गोविन्दो गोविदां पतिः इह शिवप्रसुद्धगुरुवदी कृष्णस्त्रिपग्रवस्कृष्णः ससामनः दुःशिवकृष्णस्कृष्णस्त्रिवस्पसं ससं ससंग्रह प्रसं ससं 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 मरीचिर्दमनो हंससुपर्णो भुजगोटमहिरण्यानाभसुतपाः पद्मनाभ प्रजापति मरीचिर्दमनो हंससुपर्णो भुजगोटमहिरण्यानाभसुतपाः प्रजापति हजापति अमृत्यो सर्वद्रकसिमसन्धाता सन्धिमानस्थिरः अजो दुर्मर्षण शास्ता विश्रुतात्मा सुरारिः दूरुर्गुरुतमो धाम सत्य सत्य पराक्रमः निमिषो निमिषास्रग्विवाचस्पतिरुदारधीः अग्रणीत्रामणि श्रीमान् न्यायो नेता समीरणः सहस्रमूर्धा विश्वात्मा सहस्राक्ष सहस्रपातम् आवर्तनो निवृतात्मा संवृत संप्रबल
मर्दनः संवर्तको वह्निरनिरोधरणीधरः सुप्रसाद प्रसन्नात्मा विश्वबुद्धिभुः सत्कर्ता सत्कृतः साधुर्जनुर्नारायणो नरः असंख्यो प्रमेयात्मा विशिष्टः शिष्टकृच्छ्रुति सिद्धार्थ सिद्ध संकल्प सिद्धिदः सिद्धिसाधनः वृषाहि वृषभो विष्णु वृषपर्वा वर्षसरः वर्धनो वर्धमानश्च विविक्तः श्रुतिसागरः सुभुजो मुर्धरो वाग्मी महेन्द्रो वसुतो वसुहनेकरूपो वृद्धद्रूपशिवि विष्णुप्रकाशनः ओजतेजोद्युक्तिधरः प्रकाशात्मा प्रतापनः रदम् स्पष्टाक्षरो मन्त्रश्चन्द्रांशुर्भास्करद्युतिः अमृतांशोद्भवो भानुः सुरेश्वरः औषधं जगतसेतुः सत्यधर्मपराक्रमः भूतभव्यपवनाथपवनपावनो नरः कामः कामकृतान्तकामः कामप्रदतमः युगादिगद्योगावर्तो नैकमायो महाशनः अदृशो व्यक्तरूपश्च सहस्रजिदनन्तजिदभृत्रिः विष्णो विशिष्टशिष्टेष्टः शिखण्डीनहुषो विश्वक्रोधः क्रोधकृत्कर्ता विश्वबाहुर्महीधरः प्रचूतप्रथितप्राणप्राणदो वासवानुजः पानतिरधिष्ठानमप्रमटप्रतिष्ठितः कर्तिकः स्कन्दः स्कन्दधरो धुरो यो वरदो वायुवाहनः वासुदेवो बृहद्भानुरादिदेव पुरन्दरः अशोकस्तारणस्तारशूरशौर्यजनेश्वरः अनुकूलशतावर्त पद्मि पद्मनिभेक्षणः तृप्तिसेवन् पद्मनाभोरविन्दाक्ष पद्मगर्भशरीरपृणमहारधितो वृद्धात्मा महाक्षुगरुद्धध्वजः कृन्तिः अतुलशरमो भीमः समयज्ञो हविर्हरिः सर्वलक्षणलक्षण्यो लक्ष्मीवान् समितिञ्जयः अगनादिमपजलसि विजाहदरदसरायो नमः दशारशूरः तुलसिरोगीनशाह प्रमकीर्तिससूरः सजन्तिः अतुलशरमो भीमः समयज्ञो हविर्हरिः सर्वलक्षणलक्षण्यो लक्ष्मीवान् समितिञ्जयः वन्कनसि विजाहदरदसरायो नमः प्रचिनाङ्गमशारशूरः तुलसिरोगीनशराङ्गम्यमकीर्तिससूरः सजन्तिः अतुलशरमो भीमः समयज्ञो हविर्हरिः सर्वलक्षणलक्षण्यो लक्ष्मीवान् समितिञ्जयः वन्कनसि विजाहदरदसरायो नमः प्रचिनाङ्गमहाशारशूरः तुर्भो भीममाह सर्वज्ञो प्रशिनाङ्गमजन्तितः वृक्षसरोरोहितो मार्गो हेतुर्दा अमोदरः शाह महीधरो महाभागो वेगवान् विनाशनः लव वृक्षसरः कुर्दुमान् जनः समृद्धा सत्रस समृद्धोहितीकः शक्करमहामिदूपः कथमहमेतियः करः कुर्दुमः जलः कुर्दुममाहवान् जगः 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 सज्जनामः वै जनामलमजलिजनिवसूपसृति समयत चिन्तिहाः च शिन्तिः अग्निचिर्दमनोऽहं ससुपर्णो भुजगोटमहिरण्यानावसुतपाः प्रजापति हजापति अग्निचिर्दमनोऽहं ससुपर्णो भुजगोटमहिरण्यानावसुतपाः प्रजापति हजापति षडोष्ण्यलक्ष्म्यो लक्ष्मीवान् त्रेवादिमहादत्यदिनाचादिनमीजन्निमं पुरं पेडिनान्यमर्जया च गदियानि तुमक्तान्तरीमियो तुमरियो उद्भवक्षोभणो देव श्रीगर्भ परमेश्वर करणं कारणं कर्ता विकर्ता गहनो गुहक्षुत्र व्यवसायो व्यवस्थान संस्थान स्थानदो ध्रुव परद्धि परमस्पष्टस्तुष्ट पुष्ट शुभेक्षणापूर्ति रामो विरामो विरजो मार्गो नेयो नेयः वीरशक्तिमतां श्रेष्ठो धर्मो धर्मविदूतम वैकुण्ठपुरुष प्राणद प्रणव पृथु हिरण्यगर्भः शत्रुघ्नो व्याप्तो वायुरधोक्षज ऋतुषु दर्शनकालः परमेष्ठी परिग्रह उग्रः संवत्सरो दक्षो विश्रामो विश्वदक्षिणापूर्ति विस्तारस्थावरस्थाणुः प्रमाणं बीजं व्ययम् अर्थोऽनर्थो महाकोशो महाभोगो महाधनः पूर्ति
अनिर्विण्णस्थविष्ठो भूर्धर्मयूपो महामख नक्षत्रनेमिर्नक्षत्री क्षमक्षामासमीहनफोर्ति यज्ञ इज्यो महेज्यश्च क्रतुशत्रं सतां गति सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमूटमाफोर्ति सुव्रतः सुमुखः सूक्ष्मः सुघोषः सुखदः सुर्त मनोहरोजितक्रोधो वीरबाहुर्विदारण स्वापणश्ववशो व्यापी नैकात्मानैककर्मकृत् वत्सरो वत्सलो वत्सी रत्नगर्भो धनेश्वरः फूर्ति धर्मगुप्धर्मकृद्धर्मी सदसक्षरमक्षरम् अविज्ञाता सहस्रांशुर्विधाता कृतलक्षण गभस्तिनेहि सत्त्वस्थ सिंहो भूतमहेश्वरः आदिदेवो महादेवो देवेशो देवभृद्गुरुफोर्ति उत्तारो गोपतिर्गोप्ता ज्ञानगम्या पुरातनः शरीरभूतभृद्भोक्ता कपीन्द्रो भूरिदाक्षिणा सोमपोऽमृतपः सोमा पुरुजित् पुरुषोत्तमः विनयो जय सत्यसन्धो दाशारः सात्वतां पतिफोर्ति जीवो विनयिता साक्षी मुकुन्दो मिता विक्रम अम्भोनिधिरनन्तात्मा महोदधीशयोऽन्तकफोर्ति आजो महारश्वाभाव्योजिता मित्रप्रमोदन आनन्दो नन्दनो नन्दश्रत्यधर्मा त्रिविक्रमफोर्ति महर्षि कपिलाचार्याः कृतज्ञो मेदिनीपति कृपदस्त्रिदशाद्याक्षो महाशृङ्गाकृतान्तकृत्फोर्ति महावराहो गोविन्दः सुषेणा कनकाङ्गदी गुह्यो गभीरो गहनो बुद्धश्चक्रगदाधरफोर्ति वेधास्वाङ्गोजितस्कृष्णो दृद्धः सङ्ख्यषणोच्युत वरुणो वारुणो वृक्षपुष्कराक्षो महामनाफोर्ति भगवान् भगः आनन्दी वनमाली हलायुध आदित्यो ज्योतिरादित्यस्निकीष्णिष्णुर्गतिसत्तमफोर्ति रिवेन्द्रिफार्हथमास्मि फाधथवुसारिरिनेर्हमि आदित्यकं फस्मनसेत्मनभ्यगस्मे शकाफोर्ति महाक्रमो महाकर्मा महातेजा महोर
तेजो वृषोद्युतिधरः सर्वशस्त्रभृतांवरः प्रग्रहो निग्रहो व्यग्रो नैकशृङ्गो गदाग्रजः अत्तिसबितिमतिसबितिमतिसबितिमतिसबिति चतुर्मूर्तिश्चतुर्बाहुश्चतुर्व्यूहश्चतुर्गतिः चतुरात्मा चतुर्भावश्चतुर्वेदविदेकपात् अत्तिसबितिमतिमतिसबितिमतिसबितिमतिसबिति क्षोमावर्तो निवृत्तात्मा दुर्जयो दुरतिक्रमः दुर्लभो दुर्गमो दुर्गो दुरावाशो दुरारिहा अत्तिसबितिमतिसबितिमतिसबितिमतिसबिति शुभाङ्गो लोकसारङ्गः श्रुतन्तुस्तन्तुवर्धनः इन्द्रकर्मा महाकर्मा कृतकर्मा कृतागमः अत्तिसबितिमतिसबितिमतिसबितिमतिसबिति उद्भवः सुन्दरः सुन्दरत्ननाभा सुलोचनः अर्को वाजसनः शृङ्गी जयन्तः सर्वविजयी अत्तिसबितिमतिसबितिमतिसबितिमतिसबिति सुवर्णबिन्दुरक्षोभ्य सर्ववागीश्वरेश्वरः महाहरदो महागर्तो महाभूतो महानिधिः अत्तिसबितिमतिसबितिमतिसबितिमतिसबिति कुमुदः कुन्दरः कुन्दः पर्जन्यः पावनोऽनिलः अमृताशोऽमृतवपुः सर्वज्ञः सर्वतोमुखः अत्तिसबितिमतिसबितिमतिसबितिमतिसबिति शुलभः सुव्रतः सिद्धः शत्रुजिच्चतुतापनः न्यग्रोधोदुम्बरोष्पठश्चाणुरान्ध्रनिषूदनः अत्तिसबितिमतिसबितिमतिसबितिमतिसबिति सहस्रार्चि सप्तजीवः सप्तैधाः सप्तवाहनः अमूर्तिरणघो चिन्त्यो भयकृद्भयनाशनः अत्तिसबितिमतिसबितिमतिसबितिमतिसबिति अन्नुर्बृहत्तृषः स्थूलो गुणभृनिर्गुणो महान् अधृतः स्वधृतः स्वास्यः प्राग्वंशो वंशवर्धनः नोकन्दीकर्तः शूद्रियारः सर्वकामदः भाश्रमः श्रमण्णः क्षमा सुपर्णो वायुवाहनः अध्निनोर्धरोधनुर्वेदो दण्डोदमायितादमः अपराजितः सर्वशहो नियन्ता नियमो यमः शत्ववान सात्विकः सत्यसत्यधर्मपरायणः अभिप्रायः प्रियार्होर्हः प्रियकृत्प्रीतिवर्धनः विहाय स गतिर्ज्योतिः सुरुचिर्हुतभुग्विभुः रविर्विरोचनः सूर्यः सवितारविलोचनः अनन्तो हुतभुग्भोक्ता सुखदोनैकजोऽग्रजः अनिर्विण्णः सदामर्षीलोकाधिष्ठानमद्भुतः नो वत्सो सोमा सनातनतमः कपिलः कपिरव्ययः स्वस्तिदः स्वस्ति कृच्छ्वस्ति स्वस्ति भुक्वस्ति दक्षिणः अत्तिसबितिमतिसबितिमतिसबितिमतिसबिति अरौद्रः कुण्डली चक्री विक्रम्यूर्जितशासनः श्वब्दातिगः शब्दसः शिशिरः शर्वरीकरः अक्रूरः पेशलो दक्षो दक्षिणक्षमिन्नाम्बरः विद्वट्टमो वीतबाय पुण्यश्रवन्न कीर्तनः उत्तारणो दुष्कृतिः पुण्यो दुष्स्वप्ननाशनः वीरहारक्षणः सन्तो जीवनः पर्यवस्थितः अनन्तरूपोऽनन्तश्रीर्जितमन्युर्भयापः चतुरश्रो गभीरात्मा विदिशो व्यादिशो दिशा नोकदसुरफण्डीघोषिवित्तः नोमैर्तनः निजशत्रविबन्धुभीवनः पर्यवस्थितः वर्गैजेपग्रामस्मृतिध्यासन्न स प्राप्यति कुत्रदात तन्तु कुण्डैः कित्रमदः स्मितिनां भगाने विसिरकां विदः पात्रणः रेञ्जीवनो नदिश्रोत्रारे वेष्मुगाखतमनः ग्रग्रहो सत्तनुमान शब्दशीर्षिनिधः दुधृनङ्कशिर्मा ममे निमामलन्कृविन्कुरः च सत्रमं प्रसोषो ध्रीवन् भवनञ्जयिदः अमृतो न हर्प्रहशो दीवन् मनन् ऋतुधा स्मरे गोजा मुद्मापराजकुदो गुणो नवर्नोहर्तिवर्धनः श्रुतुरट्टणोः श्रद्धराजकौतुनः न्यशिरि नदिश्रोषवनागनः पूर्णबाहः गणासन्मनः युब्रशर्मिष्मृतफ्नाजिक्नाम करेगः अर्दिदरी महालित्रञ्जीगारि पुंरुनाथहुत्तशिरोबाण शुभर्चकैसिन पुन्द्रवनां हतिं वत्सरागः चसलन वितर्माहत् शिवप्नमीरतनः मृगमर्णिकुमनघाति सिंहर्करानाथा ध्योन्दाकर कृष्णन हर्मिकर्तरनन्तो पर्थुहात सिप्रसिर्चञ्चकदन्यमहागलगानः नृगनामन् काजुग्नूननाय राजैवट्ठोगो अर्थनाशक्तूनर्चेवानेकद्नाकं तरोवः प्राकलनारुस्पर्शनक्षुगहोगणोगुलं तपशक्तुनो स्वप्नपदो कुन्तिलता सर्वपङ्गकृष्माजकाः सर्वसरर्किनो वित्तिपुण्यपरक्षरतनो तक्षातातनो अत्रो प्रणेतरो नाभिनन्तिदश्मु आनादिर्भूर्भुवो लक्ष्मी सुवीरुचिराङ्गदः जननो जनजन्मादिर्भीमो भीमपराक्रमः आनादिर्भूर्भुवो लक्ष्मी सुवीरुचिराङ्गदः जननो जनजन्मादिर्भीमो भीमपराक्रमः आधारनिलयो धाता पुष्पहासः प्रजागरः ऊर्ध्वगः सत्पथाचार प्राणद प्रणवः पणः आधारनिलयो धाता
प्रदाता पुष्पहासः प्रजागरः ऊर्ध्वगः सत्पथाचार प्राणद प्रणवः पणः ब्रह्माणं प्राणनिलय प्राणभृत् प्राणजीवन ब्रह्माणं प्राणनिलय प्राणभृत् प्राणजीवनः तत्त्वं तत्त्वविदेकात्मा जन्म मृत्युजरादिगः तत्त्वं तत्त्वविदेकात्मा जन्म